மகாலய பட்சத்தில் சொல்ல வேண்டிய பித்ருஸ்துதி. ஸ்ரீ பிரம்ம உவாச நோ ஓம் நம பிதரே ஜன்மதாத்ரே சர்வதேவமயாய ச சுகதாய பிரசன்னாய சுப்ரீதாய மகாத்மனே சர்வயஜ்ஞஸ்வரூபாய ஸ்வர்காய பரமேஷ்டினே சர்வதீர்த்தாவலோகாய கருணாசாகராய ச நம சதா ஆசுதோஷாய சிவரூபாய தே நமः சதா அபராத க்ஷமினே சுகாய துகதாய ச துர்லபம் மானுஷமிதம் யேன லப்தம் மயா வபுः சம்பாவனீயம் தர்மார்த்தே தஸ்மை பித்ரே நமோ நமः. தீர்த்தஸ்நானதபோஹோம ஜபாதீயஸ்ய தர்சனம் மகாகுரோश्च गुरवे तस्मै पित्रे नमो नमः. यस्य प्राणाभस्तवनात् कोटिशः पितृतर्पणम् अश्वमे च ततैस्तुल्यं तस्मै पित्रे नमो नमः. इदं स्तोत्रं पितुः पुण्यं यः प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् तिथुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञदातिवाञ्छितं नानापकर्म कृत्वादि यस्तौति पितरं सुतः सध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत्. पितृप्रीतिकरो नित्यं सर्वकर्माण्यदार्हति.